This is second part of Sri Devi Kavacha. Please listen first part first and then start listening this part of Sri Devi Kavacha. Sri Devi Kavacham is recited before performing Saptashati part. This Kavacha is a prayer made to Goddess Devi Mata to protect us, to bring success in our life and success in our every endeavor and to make our life happy and prosperous. Goddess Devi Mata, after hearing our prayer, gives us everything we ask for, makes us successful, prosperous, and happy, as well as she protects us from any danger we might be facing in our life. We need to recite it with full concentration without fail. तनौ रक्षेत् मा देवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्र्यं गूदे मोहिशवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयो नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्द्रष्टा कराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेशकौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामासान् अस्तिमेदांसि पार्वती अन्त्राणि कालरात्री च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसिन्धिषु शुक्रं ब्रह्माणि मे रक्षा छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेन् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षेन्नारायणीस्तथा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रम् इन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मी भार्यां रक्षतु भैरवी पन्थान् सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदम् एकं न गच्छेतु यदीच्छेषु शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यम् अतुलं प्राप्स्यसि भूतले पुमान् निर्भयो जायते मर्त्य सङ्ग्रामेषु अपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानाम् अपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येषु अपराजितः जीवेत् वर्षशतं साग्रमम् अपमृत्युविवर्जितः
नश्यन्ति व्याधया सर्वे भूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचानि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजायाश्चोपदेशिकाः सहजा कूलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नति भवेत् राज्ञः तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ इति देव्याः कवचं संपूर्णम्। हे देवी कवच सप्तशती पाठ करण्यापूर्वी म्हटले जाते। या देवी कवचामुळे आपल्या सर्व शरीराला सुरक्षितता मिळते आणि आपल्याला सर्व कार्यामध्ये यश तसेच आपल्या जीवनात सुख समृद्धी शांती लाभते।